तीसरी कारिका है भूषण सार की। फल व्यापारयोस्तत्र फले तंयक्षिणादयः व्यापारे सपस्नमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इति एषा कारिका वैयाकरणभूषणसारस्य तृतीया कारिका वर्तते। कारिकायाः कोऽर्थः इति चेत् उच्यते फलव्यापारयोस्तत्र तत्र तत्र इत्यस्य अर्थः धातुपस्थाप्ययोः फलव्यापारयोः। तो तत्र इत्यस्य को अर्थः धातुपस्थाप्ययोः फलव्यापारयोः अस्ति एव। तर्हि तत्र धातुपस्थाप्ययोः फलव्यापारयोः फले तङादयः आश्रयान्वयं द्योतयन्ति इति अन्वयः। पूर्वार्धस्य अन्वयः फलव्यापारयोस्तत्र फले तङयक्षिणादयः है कि नहीं आश्रयान्वयं द्योतयन्ति इत्यस्य अन्वयः अत्रापि करणीयः और अधः अपि करणीयः अस्य अन्वयः। तर्हि अर्थः भवति तत्र धातुपस्थाप्ययोः फलव्यापारयोः तङादयः फले आश्रयान्वयं द्योतयन्ति इति पूर्वार्धस्य अर्थः। उत्तरार्धा कारिका का तर्हि व्यापारे सपस्नमाद्यास्तु द्योतयन्त्याश्रयान्वितम्। तत्र फलव्यापारयोः व्यापारे तत्र फलव्यापारयोः व्यापारे आश्रयान्वयं द्योतयन्ति सपस्नमादयः इति उत्तरार्धस्य अर्थः है कि उत्तरार्धा या कारिका वर्तते तस्य अर्थः तस्याः अर्थः। तर्हि फलव्यापारयोः तत्र धातुपस्थाप्ययोः फलव्यापारयोः फले आश्रयान्वयं द्योतयन्ति तङादयः अथ च तत्र धातुपस्थाप्ययोः व्यापारे आश्रयान्वयं द्योतयन्ति सपस्नमादयः इति भवति अस्याः कारिकायाः अन्वयः है कि नहीं अर्थश्च। तर्हि अर्थात धातुपस्थाप्य जो धातु फलव्यापारयोः इत्यत्र निर्धारणे सप्तमी वर्तते है कि नहीं षष्ठी वा वर्तते यतश्च निर्धारणमनेन। तर्हि फलव्यापारयोः फलञ्च व्यापारश्च इति फलव्यापारौ तयोः फलव्यापारः अतः फलव्यापारयोः फले एवमेव फलव्यापारयोः व्यापारे तो फले आश्रयान्वयं द्योतयन्ति तगादयः ये तङयक्षिणादयः ये प्रत्ययाः भवन्ति तत्र फलाश्रयस्य बोधो भवति फलाश्रयस्य बोधो भवति फलाश्रयस्य द्योतकाः भवन्ति। तर्हि फलाश्रयस्य इत्युक्ते कर्मणः द्योतकाः भवन्ति यतोहि फलाश्रयत्वं कर्मत्वं तर्हि कर्मणः द्योतकाः भवन्ति तङयक्षिणादयः है कि नहीं। अथ च व्यापारे आश्रयान्वयं द्योतयन्ति सपस्नमादयः यतोहि व्यापारे आश्रयान्वयं द्योतयन्ति इत्युक्ते व्यापाराश्रयं द्योतयन्ति। व्यापाराश्रयः कः भवति कर्ता भवति अतः कर्तारं बोधयन्ति द्योतयन्ति सपस्नमादयः। तर्हि कर्तृद्योतकाः सपस्नमादयः कर्मद्योतकाः तङयक्षिणादयः है कि नहीं इति अस्याः अर्थः। तर्हि यत्र यत्र किं भवन्ति ये तङयक्षिणादयः भवन्ति तत्र तत्र कर्मणः बोधो भवति यत्र यत्र सपस्नमादयः भवन्ति तत्र तत्र कर्तुः बोधः भवति है कि नहीं। तर्हि इति व्याप्तिः भवति है कि नहीं। फलव्यापारयोः में यदि फल निर्धारणे षष्ठी सप्तमी वा यत्र भवति तत्र बहुवचनान्तस्य प्रयोगः भवति नृणां द्विजः श्रेष्ठः नृणां नृस्वा द्विजः श्रेष्ठः है कि नहीं। तर्हि अत्र यदि अत्र तु द्विवचनं वर्तते बहुवचनं नास्ति तर्हि यदि निर्धारणषष्ठी न स्वीक्रियते तर्हि तत्र मध्ये इत्यस्य शेषः बोध्या मध्ये पदस्य शेषः बोध्या तर्हि किं भवति फलव्यापारयोः मध्ये फले आश्रयान्वयं द्योतयन्ति तङयक्षिणादयः और फलव्यापारयोः मध्ये व्यापारे
आश्रयान्वयं द्योतयन्ति सप्सनमादयः इति अस्याः कारिकायाः अर्थो भवति, है कि नहीं। अर्थात कर्ता के द्योतक जहाँ जहाँ तंग यक चिड़ादि होते हैं वहाँ वहाँ कर्म का बोध होता है, और जहाँ जहाँ सप्सनमादि होते हैं वहाँ वहाँ कर्ता का बोध होता है कि नहीं। किसके द्वारा? तो आख्यातेन, है कि नहीं, आख्यातेन तत्र, क्योंकि आख्यात का कहीं कर्ता अर्थ होता है, कहीं कर्म अर्थ होता है। आपत्ति क्या थी? तो आपत्ति यही थी, इसके कारिका के पूर्व में लिखा इसीलिए कि ननु आख्यातस्य कर्तृकर्मशक्तत्वे पचत इत्यादौ कर्तृमात्र बोधवत् कर्मात्रस्यापि बोधापत्ति इत्याशय, है कि नहीं। अर्थात आख्यात की शक्ति जब किस में हो गई? कर्ता और कर्म में हो गई, तब आख्यात जहाँ रहेगा वहाँ दोनों अर्थ का बोध होता है कि नहीं। तो जैसे कर्ता का बोध होता है वैसे कर्म का भी बोध होने, जैसे पचति कहे, पचति में जो ती है वो आख्यात है, उससे जैसे केवल कर्ता का बोध होता है, केवल कर्ता का, कर्तृमात्र बोधा बोध, है कि नहीं, केवल कर्ता मात्र का बोध होता है, कर्म का बोध नहीं होता। वैसे उससे क्या, किसका बोध होने लगे? कर्म मात्र का भी बोध होने, कर्म का भी बोध होने लगे, लेकिन होता नहीं है, ये आपत्ति है। अतः कैसे क्या हो गया? कहाँ पर आख्यात से कर्ता का बोध होगा, कहाँ पर आख्यात से कर्म का बोध होगा, इसमें कोई अनुगमक तत्व नहीं है, इसलिए अव्यवस्था हो गई, है कि नहीं। कुत्र भ्रमः भविष्यति, कुत्र कर्तुः बोधः भवति, कुत्र च कर्मणः बोधः भवति इत्यत्र किमपि विनिगमकं नास्ति। तर्हि अनुगमनकरणाय एषा कारिका वर्तते। किं? फलव्यापारयोस्तत्र फले तंयच्चिणादयः व्यापारे सप्सनमाद्यास्तु द्योतयन्त्याश्रयान्वितम्। अब अधुना अनुगमकं संजातं। यत्र तंयच्चिणादयः भवति तत्र आख्यातेन कर्मणः बोधः भवति, यत्र च सप्सनमादयः भवन्ति तत्र आख्यातेन केवल कर्तुः बोधः भवति। यथा पचति इत्यत्र आख्यात तत्र सप्सनमादेः समिभ्यारः वर्तते, अतः तत्र आख्यातेन कर्तुः मात्र बोधः भवति, कर्मणः बोधः न भवति, है कि नहीं। यत्र च पच्यते इत्यादौ यकादीनां समिभ्यारः भवति, अतः तत्र कर्ममात्रस्य बोधः भवति, तत्र कर्तुः बोधः न भवति इति अनुगमकं संजातं वर्तते। अतः व्यवस्था भवति, नास्ति समस्या, है कि नहीं। पुनः तर्हि व्याप्तिः इदानीम् अधुना संजाता। द्योतयन्ति माने बोधयन्ति, है कि नहीं। बोधयन्ति का मतलब व्यञ्जनया बोधयन्ति, व्यञ्जनया, हाँ, व्यञ्जनया बोधयन्ति इत्यस्यापि अर्थः वर्तते। कर्म विषयक बोधजनकत्व प्रकारक तात्पर्येण उच्चरितम् इति व्यञ्जनया बोधयन्ति। अर्थात अत्र आख्यात पदम, है कि नहीं, अत्र आख्यात प्रत्ययः कर्म यत्र तंयक् चिणादीनां समिभ्यारः भवति तत्र आख्यात पदम कस्य बोध तात्पर्येण उच्चरितं भवति? तर्हि तंयक् चिणादयः व्यञ्जनया बोधयन्ति यत् अत्र आख्यात पदम कर्म मात्र विषयक बोध तात्पर्येण उच्चरितम् इत्येव व्यञ्जनया वृत्त्या बोधयन्ति इति द्योतयन्ति इत्यस्य आशयः, तात्पर्यं, समझे कि नहीं। तथैव यत्र कर्तुः अपि, जहाँ सप्सनमादि होंगे वहाँ भी ऐसे व्याप्ति बना लेना चाहिए कि सप्सनमादयः यत्र भवन्ति तत्र आख्यातेन किं भवति? आख्यात प्रत्ययः कर्तृमात्र बोध तात्पर्येण उच्चरितम् इति सप्सनमादयः व्यञ्जनया वृत्त्या बोधयन्ति, है कि नहीं। तर्हि व्याप्तिः अधुना संजाता। यत्र यत्र तंयक् चिणादि समिभ्यारः तत्र तत्र आख्यातस्य कर्म बोधकत्वम्, है कि नहीं। यत्र यत्र तंयक् चिणादीनां समिभ्यारः तत्र तत्र आख्यातस्य कर्म द्योतकत्वं कर्म बोधकत्वम् इति। तथैव यत्र यत्र सप्सनमादीनां समिभ्यारः तत्र तत्र आख्यातस्य कर्तृबोधकत्वं कर्तृद्योतकत्वम् इति अन्वयव्याप्तिः संजाता। तथैव व्यतिरेकव्याप्तिः अपि भवति। यत्र यत्र आख्यातस्य कर्मबोधकत्वाभावः तत्र तत्र तंयक् चिणादि समिभ्याराभावः। यत्र यत्र आख्यातस्य कर्मबोधकत्वाभावः तत्र तत्र आख्यातस्य नहीं तत्र तत्र तंयक् चिणादि समिभ्याराभावः, है कि नहीं। तथैव यत्र यत्र आख्यातस्य कर्तृबोधकत्वाभावः
तत्र तत्र सवादिसमभिहार सप्श्रमादिसमभिहाराभावः इति व्यतिरेकव्याप्तिः अपि भवति है कि नहीं। तस्मात् इदानीं सिद्धं जातं यत्र यत्र यगादिसमभिहारः तत्र तत्र आख्यातस्य कर्मबोधकत्वं कर्म यगादिसमभिहारः तत्र तत्र आख्यातस्य कर्मबोधकत्वम् यत्र यत्र सप्श्रमादिसमभिहारः तत्र आख्यातस्य कर्तृबोधकत्वम् इति सिद्धं सञ्जातं है कि नहीं इति भवति कारिकायाः अस्याः अर्थः।